वर्षे अद्य श्रद्धा भक्ति उल्लासेन समं जन्माष्टमी पर्वायोजनम् भगवतः श्रीकृष्णस्य जन्मस्थलीं मथुरां समेत्य देशस्य मन्दिरेषु श्रद्धालूनां सागरः मन्दिरेषु गृहेषु च सविशेषं सज्जिताः कान्हा विशिष्ट प्रदर्शिन्यः गोवा देशस्य प्रथमं राज्यम् अथ च दादरा नगर हवेली तथा दमन द्वीपश्च प्रथमं केन्द्रशासित राज्यम् संवृत्तं यत्र हि प्रत्येकं गृहं हर घर जल इत्यभियानेन संवलितं गोवा राज्यस्य सर्वेषु 63,000+ संख्याकेषु गृहेषु अथ च दादरा नागर हवेली तथा च दमन दीवस्य 85,000+ ग्रामीण गृहाणि अधुना नल द्वारा जलं प्राप्नुवन्ति बिहार राज्ये नीतीश मन्त्रिमण्डलम् आलक्ष्य विवादः विधिमन्त्रणानन्तरं कृषिमन्त्री सुधाकरसिंह अपि लक्षीकृतः तण्डुलप्रवञ्चनायाः आरोपः लेशी सिंहं विरुध्य जदयू विधायकः बीमा भारती विरोध प्रदर्शनं करोति राज्ये मासाभ्यन्तरे एव आपराधिक प्रकरणानि प्रवर्तन्ते दूरसंचार विभागः दूरसंचार वितरक समवायेभ्यः स्पेक्ट्रम इति विस्तार सौविध्यम् आवंटयत् आगामि मासात् 5G सेवाः समारब्धुं सज्जतायै उक्तम् सप्तदिनानि यावत् अनुष्ठितः आसीत् स्पेक्ट्रम वितरण कार्यक्रमः अपि च क्रीडा वार्तायां तिस्त्रीणाम् एकदिवसीय क्रिकेट स्पर्धा मालिकायाः प्रथमे द्वन्द्वे भारतं जिम्बाब्वे दलं समेषां क्रीडकानां सुरक्षापूर्वकं पराजयत् स्पर्धायां शून्यं विरुध्य एकेन अंकेन अग्रत्वम् शिखर शुभमनौ धावनांकानां अर्धशतकम् अधिगतवन्तौ अभिवादये अहमस्मि लता अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज वार्ता प्रसारणे अथ वार्ताः अशेषे हि देशे अद्य सश्रद्धं सोल्लासं भक्त्या च भगवतः श्रीकृष्णस्य जन्मोत्सव पर्व कृष्णजन्माष्टमी आमान्यते भगवतः कृष्णस्य आराधनाय श्रद्धालवः मन्दिरेषु यान्ति हाथी घोड़ा पालकी जय कन्हैया लाल की नंद के आनंद भयो जय कन्हैया लाल की इति च उद्घोषः प्रतिगृहं गुञ्जायमानः अस्ति अवसरेस्मिन् उत्तर प्रदेशस्य मथुरायां वृंदावने च विशेष कार्यक्रमाः समायोज्यन्ते भगवतः कृष्णस्य जन्मस्थलीं बांके बिहारी मन्दिरं प्रेम मन्दिरं इस्कॉन मन्दिरं श्रीकृष्ण जन्म मन्दिरं च समेत्य सहस्राधिकेषु मन्दिरेषु अद्य विशेषाकर्षणता सुशोभते जन्माष्टमी पर्व आलक्ष्य जनेषु महदुत्साहः अस्ति एकतः श्रद्धालवः विभिन्नेषु सार्वजनिकस्थलेषु भगवतः कृष्णस्य आकर्षक प्रदर्शनीम् अवलोकयन्ति अपरतः विपणिष्वपि विशेषसज्जतायाः पूजार्चनायाः च सामग्रे विशेषोत्साहः दृश्यते राष्ट्रपतिः श्रीमती द्रौपदी मुर्मूवर्या सर्वेभ्यः देशवासिभ्यः श्रीकृष्णजन्माष्टमी पर्वणः शुभकामनाः प्रायच्छत् राष्ट्रपतिः स्वीये सन्देशे अकथयत् जन्माष्टमी पर्वणः पावने अस्मिन् अवसरे अहं सर्वेभ्यः नागरिकेभ्यः प्रवासी भारतीयेभ्यश्च श्रीकृष्ण जन्माष्टमी पर्वणः शुभाशंसनानि वितरामि भगवतः कृष्णस्य जीवने शिक्षायां च लोककल्याणस्य सदाचारस्य सन्देशः समाहितः अस्ति सः निष्कामकर्मणः शिक्षां प्रायच्छत् अपि च जनान् धर्ममार्गम् अनुसरन् परमसत्यस्य विषये प्रत्यपादयत् अहं कामये यत् श्रीकृष्णजन्माष्टमी पर्व इदम् अस्मभ्यं मनसा वाचा कर्मणा सदाचारस्य मार्गम् अनुसर्तुं प्रेरणां दद्यात् गोवा हर घर जल इति प्रतिगृहं जलयुतं प्रथमराज्यम् अभवत् एवमेव दादरा नगर हवेली दमनः दीवश्च गृहे जलसंयुताः केन्द्रशासित प्रदेशाः प्रसिद्धाः तत्रत्य सर्वे ग्रामाः ग्रामसभापक्षतः पारितेन प्रस्तावद्वारा स्वात्मानं प्रतिग्रामं जलग्रामरूपेण उद्घुष्टवन्तः इत्थं गोवायाः 63,000+ ग्रामपरिवाराः अनया योजनया लाभान्विताः जाताः एवमेव दादरा नगर हवेली दमन दीव इत्येतेषु केन्द्रशासित प्रदेशेषु 85,000+ परिवाराः स्वच्छजलं प्राप्तुं शक्नुवन्ति
जलशक्ति मन्त्रालयः प्रतिपादितवान् यत् सत्यपि कोविड महामार्याः संकटे पञ्चायत प्रतिनिधीनां जलसमितीनां जनपदानां केन्द्र राज्य शासित प्रदेशानां च अधिकारिभिः विहितैः अथक प्रयासैः हर घर जल इति प्रतिगृहं जलाभियानं सफलतां गतम्। प्रधानमंत्री नरेन्द्र मोदी अद्य मध्याह्ने आभासीय माध्यमेन गोवायां आयोजिते हर घर जल इति उत्सवं संबोधयिष्यति। कार्यक्रमे अस्मिन् केन्द्रीय जलशक्ति मंत्री गजेन्द्र सिंह शेखावतः गोवा राज्यस्य मुख्यमंत्री प्रमोद सावंतश्च उपस्थास्येते। अवसरे अस्मिन् जलस्य ऋण परिशोधनाय QR कोड ऋण परिशोधन प्रणाली अपि समारप्स्यते। यदा आरभ्य बिहारी नीतीश कुमारः दलं परित्यज्य राष्ट्रीय जनता दलेन साकं प्रशासनं व्यरचयत् तदा आरभ्य बिहार प्रशासने अनवरतं प्रश्नचिह्नम् उत्थाप्यते। विधि मन्त्रिणं समेत्य कृषिमन्त्री अथ च रामगढ़ कैमूर विधानसभा आसनात् विधायकः सुधाकर सिंह अपि काठिन्यं सम्मुखीकरोति। सुधाकरः अस्य शताब्दस्य त्रयोदशे वर्षे दृष्टिगतस्य तण्डुल प्रवञ्चना प्रकरणस्य आरोपी अस्ति। प्रकरणे अस्मिन् अशीत्यधिकाः प्राथमिक्यः पञ्जीकृताः सन्ति। अपरतः जदयू नेता बीमा भारती खाद्योपभोक्ता संरक्षण मन्त्रिणं लेशे सिंहं विरुध्य विरोधं प्रकटयति। अवधेयास्पदं वर्तते यत् लेशी सिंहः हत्यायाः नैकेषु प्रकरणेषु आरोपी अस्ति। केन्द्रीय गृहमन्त्री श्री अमितशाहः नवदिल्ल्यां द्वाविंशत्यधिक द्विसहस्राब्दीकस्य राष्ट्रिय सुरक्षा रणनीति सम्मेलनस्य समापन सत्रं समबोधयत्। द्विदिवसीये एतस्मिन् सम्मेलने सः अवोचत् यत् सर्वाणि राज्याने राष्ट्रिय सुरक्षा सम्बद्ध विषयेषु शीर्ष प्राथमिकतां स्थापयेयुः। अयं हि सुरक्षा विषयः देशस्य यूनां च भावि संघर्षो विद्यते, यस्य कृते अस्माभिः एकस्यां दिशि सम्भूय प्रत्येकं स्थितौ विजयः प्राप्तव्यः अस्ति। एतदतिरिच्य आरक्षि महानिदेशक सम्मेलनस्य परिवर्तित स्वरूप सम्बद्धाः नैकाः समस्याः समाधातुम् अपि तेन सविशेषं प्रतिपादितम्। सुरक्षा विषये अनुपालनीयाः नियमाः इत्थं सन्ति। सीमवर्ति राज्यानां आरक्षि महानिदेशकाः सीमक्षेत्रे विधीयमानानि जनसांख्यिक परिवर्तनानि आलक्ष्य अनवधानतां स्थापयेयुः। सुरक्षातन्त्रं सुदृढीकर्तुम् अस्माभिः 5G प्रौद्योगिक्याः प्रयोगः विधातव्यः। आन्तरिकसुरक्षायाः क्षेत्रे जम्मूकाश्मीरे आतंक्यवादः उत्तरपूर्वे विभिन्न उग्रवादिगुल्माः वामपन्थोग्रवादीरूपेण त्रीणि कण्टकानि आसन्। तानि समाधातुम् उचितदिशि अस्माभिः बृहत् साफल्यं समधिगतम्। एतदर्थं प्रधानमन्त्रिणो मोदिनो नेतृत्वे अस्माभिः नैके विधि नियमाः निर्मिताः। राज्यैः साकं समन्वयः वर्धितः, प्रौद्योगिक्याः अधिकाधिक प्रयोगः अनुष्ठितः, अपि च अर्थसंकल्पाधारितम् आवंटनं चापि वरिवर्धितम्। न खलु केवलं प्रेषणावधि ग्रहणम् आवश्यकम् अस्ति, ड्रग्स् इत्येतस्य समूलतन्त्रमपि समूलतया समापनीयम्। अस्य मूलम् एतस्य गन्तव्यं च अभिज्ञातुम् अस्माभिः लक्ष्यीकरणीयम्। प्रधानमन्त्री प्रौद्योगिकाभियानं समारब्धवान्, किन्तु इदं हि तदा एव साफल्यम् एष्यति यदा वयम् एतस्य सर्वविधं प्रेषणं करिष्यामः। दूरसञ्चारविभागः 5G सेवानां शुभारम्भस्य मार्गं प्रशस्तं कुर्वन् दूरसञ्चार प्रचालकेभ्यः स्पेक्ट्रम् इति विस्तारम् आवंटितवान्। गतदिने देयमान प्रदानानन्तरं कतिपय होरासु एव विस्तार कार्येभ्यः पत्राणि प्रकाशितानि। एतत् सन्दर्भे सूचनां प्रकाशयन् केन्द्रीयः संचार इलेक्ट्रॉनिक्स सूचना प्रौद्योगिकी मंत्री अश्विनी वैष्णवः ट्वीट संदेशं लिखितवान्। सः कथितवान् यत् संचार समवायेभ्यः 5G स्पेक्ट्रम इत्येतस्य विस्ताराय पत्राणि प्रकाशितानि सन्ति। दूरसंचार सेवा प्रदातृभ्यः अनुरोध अस्ति यत् ते 5G इति सौविध्यस्य शुभारम्भार्थं सज्जताः भवन्तु।
केन्द्रीय मार्ग परिवहन राजमार्ग मंत्री नितिन गडकरी ही प्रत्यपादयत यत नैतिकता अर्थव्यवस्था पारिस्थितिकी पर्यावरणश्च देशस्य चत्वारः महत्वपूर्ण स्तंभाः सन्ति। गडकरी ह्यः मुंबईयां भारतस्य प्रथम वैद्युत द्वितलयुतस्य वातानुकूलित बसयानस्य उद्घाटनावसरे संभाषते स्म। असौ प्रदूषण मुक्त भारतम् इति विषये सबलं प्रत्यपादयत् यत् 35%मितं प्रदूषणं पेट्रोल डीजल इति शिलातैलाभ्यां भवति। केन्द्रीयः गृहराज्यमन्त्री नित्यानन्दरायः उज्बेकिस्तानस्य द्विदिनात्मिकीं यात्राम् उद्दिश्य ताशकन्दनगरं सम्प्राप्तवान्। सः तत्र एससीओ इंटीरियर मिनिस्टर्स मीट इति सम्मेलने सहभागं कृतवान्। केन्द्रीय मंत्री सूचितवान् यत् भारतम् आतंकवादस्य अथ मादकपदार्थानां अवैधाचारं समेत्य साइबर सुरक्षा सुदृढयितुं कार्यं समाचरति। एतत् सन्दर्भे भारतम् अन्यदेशैः समं संवाद समन्वय पूर्वकं सजवं पदक्रमान् उत्थापयति। इतः प्राक् गृहराज्यमन्त्री पूर्व प्रधानमन्त्रिणे स्वर्गीये लाल बहादुर शास्त्री वर्यस्य प्रतिमायां पुष्पाञ्जलिम् अर्पितवान्। अवधेयं यत् उज्बेकिस्ताने वसन्तः भारतीयाः तदीयं स्वागतं विहितवन्तः। तेन प्रवासी भारतीयानां एकं उपवेशनं सम्बोधितं। सममेव द्वयोः देशयोः पारस्परिक सम्बन्धेषु प्रवासीनां योगदानं च प्रशंसितम्। श्रीलंका देशस्य राष्ट्रपतिः रानिल विक्रमसिंघे सत्ता संभालनानन्तरं प्रथमं तावत् एकं जापान देश सम्बन्धे साक्षात्कारं प्रकाशितवान्। दूरभाष माध्यमेन प्रकाशिते साक्षात्कारे तेन जापान देशः अध्यर्थितः यत् सः श्रीलंकां आर्थिक संकटात् परित्रातुं सहायतां कुर्यात्। ऋण प्रदाने चीन देशं समेत्य अन्यैः हिंद महासागरीय देशैः समं उदात्ततां आश्रयणे सहयोगं कुर्यात्। When I was able to take a grip on the economy and I think there's been an improvement, certainly not where we want to go, but there's been an improvement. I would call that one achievement. Secondly, that we recognize the need for change. Thirdly would be that have been able to bring about some both economic and political stability. One has to call in the invite the main creditor nations. We asked Japan to do it because Japan hosted the last one in 2003. संस्कृति मंत्रालये सचिवः गोविंद मोहनः गतदिने दिल्ली स्थिते राष्ट्रीय संग्रहालये सूत्र संतति प्रदर्शनीम् उद्घाटितवान्। प्रदर्शिन्याः आयोजिका लवीना बलदोटा उक्तवती यत् अत्र संपूर्ण भारतस्य कलाकृतयः प्रदर्शिताः। अत्र भारतीया वस्त्र परंपरा प्रदर्शिता अस्ति। भारत जिम्बाब्वे दलयोर्मध्ये तिसृणाम् एकदिवसीय क्रिकेट स्पर्धानां श्रृंखला ह्यः समारब्धा अस्ति। हरारे क्रीडांगणे ह्यः क्रीडिते प्रथमे द्वन्द्वे भारतं जिम्बाब्वे दलं दश क्रीडकानां सुरक्षापूर्वकं पराजयत्। भारतस्य उभौ अपि आरम्भकर्तारौ शिखर धवन शुभमन गिल इत्येतौ अविजितौ आस्ताम्। एतत् वार्ता संस्करणम् अधुना सम्पद्यते। अभिनव वार्ताभिः सह पुनः उपस्थास्यामः। तावत् मङ्गलं भूयात्।